च धन्वदस्ममुखयोरात्म्योऽस्याम् यास्तते हस्त इषवत्पनाता भगवोपपान् अमदत्यधनस्वकं सहस्राक्षसते शुभे निशीर्यशुल्यानां मुखा शिवो नः सुमनाभवान् विद्यन्धनः कपर्दिनो विशल्यो मानवानो उता अनेशन्नस्येष आभुरस्य निषङ्गतिः याते हेतिर्मेधुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतत्त्वमयक्ष्मया परिभुजा नमस्ते अस्माजुधायानादताय सुष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणत्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधिहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सुस्मिन्दराय पिशीमते पथीनां पतये नमो नमो वक्लुषाय विव्याधिनीन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय दामिने क्षेत्राणां पतये नमो नमः सूताय हन्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वानिदाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय कृन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते रत्मनां पतये नमः नमः सहमानाय नित्याखिलाव्याधिनीनां पतये नमो नमः कृकुखाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निषेदवे परिचराय हरण्यानां पतये नमो नमः सृगाभिभ्यो विधागं सभ्यो अष्टतां पतये नमो नमो शिवभ्यो रक्तञ्जरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीशिने गिरिचराय कुलन्दानां पतये नमो नमः इषुमभ्यो धन्वाविभ्यस्तमो नमो नमः आतन्वानेभ्यः प्रतिपथानेभ्यस्तमो नमो नमः आयच्छभ्यो विसृजभ्यस्तमो नमो नमोऽस्यभ्यो विद्यभ्यस्तमो नमो नमः आसीनेभ्यश्चजानेभ्यस्तमो नमो नमः स्वभ्यो गाग्रभ्यस्तमो नमो नमः तिष्ठभ्यो भावभ्यस्तमो नमो नमः स्वभाभ्यः स्वभावने